श्रीगौरी नवरत्नमालिकास्तवः वाणीं जितशुकवाणी मलिकुलवेणीं भवाम्बुदिद्रोणीं वीणाशुकशिशुपाणिं नतिगीर्वाणीं नमामि शर्वाणीं कुवलयदननीलाङ्गीं कुवलयरक्षैकदीक्षितापाङ्गीं लोचनाभिजितकुरङ्कीं मादङ्गीं नवों शङ्करार्धाङ्गीं कमलां कमलजकान्तां कलसारसदत्तकान्तकरकमलां करयुगलविधृतकमलां विमलाङ्मलाङ्कचूडसकलकलां सुन्दरहिमकरवदनां कुन्दसुरदनां मुकुन्दनिधिसदनां करुणोज्जीवितमदनां सुरकुशलाया सुरेषु कृतदमनाम् अरुणाधरजितबिम्बां जगदम्बां गमनविजितकादम्बां पालितसुतजनकदम्बां पृथुलनितिम्बां भजे सहेरम्बां शरणागतजनभरणां करुणावर्णालय याब्जचरणां मणिमयदिव्याभरणां चरणाम्बोजातसेवकोद्वरणां तुङ्गस्तनजितकुम्भां कृतपरिरम्भां शिवेन गुहडिम्बां दारितशुम्भनिशुम्भां नर्तितरम्बां पुरोविगतदभ्यां नतजनरक्षादीक्षां दक्षां प्रत्यक्षदैवताध्यक्षां बाहीकृतहर्यक्षां चपितविपक्षां सुरेषु कृतरक्षां धन्यां सुरवरमान्यां हिमगिरिकन्यात्रिलोकमूर्धन्यां विह्यतरसुरद्रुमवन्यां वेद्मि विना त्वां न देवतामन्याम् एतां नवमणिमालां पठन्ति भक्तेहा ये पराशक्त्या तेषां वदने सदने नृत्यति वाणी रमा च परममुदा